इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुरुषोत्तम शर्मा। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अवोचत् यत् भारतं रिफॉर्म एक्सप्रेस इति दोषनिवृत्तिपथे अग्रेसरं वर्तते, येन भारतं जगतः केन्द्रत्वं वर्तते। केन्द्रीय जलशक्ति मन्त्री सीआर पाटिलः अद्य जलजीवन अभियानस्य अन्तर्गतं सेवा वितरणस्य सामुदायिक स्वामित्वस्य च सुदृढीकरणाय जलसेवा मूल्यांकनम् इति आभासीय माध्यमेन उद्घाटितवान्। बांग्लादेशस्य पूर्व प्रधानमन्त्री बीएनपी इति दलस्य अध्यक्षा च खालिदा जिया ढाकायां पञ्चत्वे निलीना। प्रधानमन्त्री नरेन्द्र मोदी तस्याः निधने शोकं प्रकटितवान्। अपि च महिला क्रिकेट क्रीडायां भारत श्रीलंकादलयोः 20-20 स्पर्धामालिकायाः पञ्चमान्तिमा स्पर्धा अद्य भविष्यति। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अवोचत् यत् भारतं रिफॉर्म एक्सप्रेस इति दोषनिवृत्तिपथे अग्रेसरं वर्तते, येन भारतं जगतः केन्द्रत्वं वर्तते। प्रधानमन्त्रिणा नरेन्द्र मोदिना अद्य ऐषमः रिफॉर्म एक्सप्रेस इति विषये सोशल मीडिया पोस्ट इति सामाजिक सञ्चारपटले एको लेखः लिखितः। अस्मिन् लेखे शासनस्य तेषां सञ्चयी कार्याणां विवरणं प्रस्तुतं, यैः जनैः शनैः बाधा निराकृताः। श्रीमोदी अवदत् यत् 25-द्विसहस्रतमे वर्षे भारतेन श्रमविधौ, व्यापारसन्धौ, ऊर्जायाम्, अन्येषु च क्षेत्रेषु देशस्य विकासगाथा, विश्वसनीयता, स्थिरता, दीर्घकालिक विश्वासः च दृष्टिंगतः। प्रधानमन्त्री अवदत् यत् एते पदक्षेपाः 47-उत्तर-2000 यावत् विकसित भारत निर्माणे सहायकाः भविष्यन्ति। प्रधानमन्त्री नरेन्द्र मोदी अद्य नीति आयोगे आगामि वर्षस्य आयव्यय संकल्पनापत्रम् आलक्ष्य देशस्य अर्थक्षेत्र विशेषज्ञैः सह उपवेशनम् अकरोत्। इदम् उपवेशनम् आर्थिकक्षेत्र विशेषज्ञानां विचारानुभवानाम् आधारेण वर्तमानार्थिक स्थितिम् अवलोक्य भावि सम्भावनायै अवर्तत। अस्मिन् उपवेशने विकासं समेधितुं दोषनिवृत्तये च विचारविमर्शो विहितः। नीति आयोगे विहिता परिचर्चा प्रशासनस्य भावि योजना निर्माणे साहाय्यं प्रदास्यति। केन्द्रीय जलशक्ति मन्त्री सीआर पाटिलः अद्य जलजीवन अभियानस्य अन्तर्गतं सेवा वितरणस्य सामुदायिक स्वामित्वस्य च सुदृढीकरणाय जलसेवा मूल्यांकनं वर्चुअल माध्यमेन उद्घाटितवान्। जलशक्ति मन्त्रालयेन उक्तं यत् जलसेवा मूल्यांकनं जलजीवन अभियान पटले समग्र पञ्चायत्र नेतृत्वे डिजिटल पेयजल सेवा कार्यक्षमता मूल्यांकनस्य साधनं वर्तते। एतत् समुदाय स्वामित्वस्य स्वमूल्यांकनरूपेण परिकल्पितम् अस्ति, यत् पुनरावर्ति मूल्ये तृतीय पक्ष सर्वेक्षणेषु अवलम्बमानात् परं ग्रामीण स्वजल सेवा वितरण व्यवस्थायाः विषये सामूहिक चिन्तनाय साहाय्यं करिष्यति। अग्रिमे वर्षे जनवरी मासस्य 26तमे दिनाङ्के हर घर जल इति योजना ग्रामेषु प्रापयेत् इति अपेक्ष्यते। अस्मिन् अवसरे श्री पाटिलः अवदत् यत् जलसेवा मूल्यांकनेन ग्रामपञ्चायताः जलापूर्ति व्यवस्थायाः संरक्षकाः भवितुं समर्थाः भविष्यन्ति, येन ग्रामसभायाः माध्यमेन लोकतान्त्रिक निर्णय प्रक्रियायाः सुदृढीकरणे साहाय्यं भविष्यति। बांग्लादेशस्य पूर्व प्रधानमन्त्री बीएनपी इति दलस्य अध्यक्षा च खालिदा जिया ढाकायां पञ्चत्वे निलीना। प्रधानमन्त्री नरेन्द्र मोदी तस्याः निधने शोकं प्रकटितवान्। खालिदा जिया 80 वर्षीया आसीत्। एकस्मिन् सामाजिक सञ्चारपटले बीएनपी इति दलेन लिखितं यत् प्रशासनेतर चिकित्सालये सा उपचर्यमाणा आसीत्। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति।
कार्मिक लोक परिवाद निवृत्ति वेतन राज्यमन्त्री डॉ जितेन्द्र सिंहः अवदत् यत् 25,200तमवर्षं जीवनात्मक कार्यस्य च सौविध्याय शासनात्मक परिष्काराय च समर्पितम् अस्ति। अद्य नवदिल्ल्यां वर्षान्त वार्ताहर सम्मेलनं सम्बोधयन् श्रीमन्त्री अवदत् यत् नागरिक जीवनस्य सुगमतां सुनिश्चेतुं सेवाप्रदातॄणां कार्यसौकर्यस्य सुनिश्चितिः आवश्यका अस्ति। मन्त्रिणा वृत्तिमेलापकं केन्द्रीकृत सार्वजनिक अभियोग निवारण निरीक्षण व्यवस्था इत्यादीनां विभागानां प्रमुखोपक्रमाणाम् उपलब्धीनां विषये अवधानं दत्तम्। कार्मिक प्रशिक्षण विभागस्य सचिवः रचना शाह अवदत् यत् 25,200तमे वर्षे 3 राष्ट्रियाजीविकोत्सवाः योजिताः, येषु विभिन्नाः मन्त्रालयाः विभागाः च प्रतिभागं कृतवन्तः। प्रायः 1,00,000 नियुक्तिपत्राणि च वितरितानि। संघलोक सेवा आयोगस्य प्रतिभा सेतु अभियानस्य उल्लेखं कुर्वन् सः सूचितवान् यत् 83,200 संस्थानानां कृते 13,000 अनुशंसित अभ्यर्थिनां विवरणानि उपलभ्यन्ते। अथ च 71,400 अभ्यर्थिभ्यः नियुक्तिपत्राणि प्रदत्तानि। अर्न्स्ट् एण्ड् यंग इति अन्ताराष्ट्रिय मानकाभिकरणेन प्रतिवेदनानुसारं भारतं 47,200 च वर्षं यावत् 26 खर्बुद डॉलर मितार्थव्यवस्था भवितुं शक्नोति। प्रतिवेदने प्रतिव्यक्तेः आयः 6 गुणाधिकमितायाः अनुमानम् अपि प्रकटितम्। 30,200तमवर्षं यावत् अमेरिका चीनयोः अनन्तरं जगतः तृतीयः सर्वतोबृहत् अर्थव्यवस्थायाः क्रमे भारतं जर्मनी जापानाभ्याम् अग्रे गमिष्यति इत्यपि आशास्यते। जगतः पञ्चम सर्वतोबृहत् अर्थव्यवस्था भवितुं भारतं पूर्वमेव महत्वपूर्णं पदक्षेपं विदधाति। अयं हि भारतस्य आर्थिकोदारीकरणनीतीनां परिणामो विद्यते। प्रतिवेदने इदमपि उक्तं यत् आगामि दशकेषु भारतस्य विकासानुमानं प्रमुख वैश्विकार्थव्यवस्थासु सर्वाधिकं भविष्यति। उपराष्ट्रपतिः सीपी राधाकृष्णनः अवोचत् यत् श्रीनारायणगुरोः शिक्षा भविष्याम् अपि जनान् प्रेरयिष्यति। उपराष्ट्रपतिः अद्य केरलस्य वरकलायां 93तमायाः शिवगिरि तीर्थयात्रायाः उद्घाटनावसरे वदति स्म। इतः प्राक् केरलस्य तिरुवनन्तपुरम नगरे मार इवोनियोस इत्याख्यस्य स्वायत्त महाविद्यालयस्य हीरक जयन्त्यवसरे उपराष्ट्रपतिः अवोचत् यत् शिक्षा विकसित भारत निर्माणे निर्णायक भूमिकां निभालयति। गृहमन्त्रिणा अमितशाहेन तृणमूल कांग्रेस दलस्य प्रशासने राज्ये व्याप्ताभ्यां भ्रष्टाचार कुप्रशासनाभ्यां कारणेन पश्चिमबंगालस्य विनाशारोपः समारोपितः। कोलकातायाम् अद्य श्रीशाहेन तृणमूल कांग्रेस दलं सुरक्षायां विफलमिति समारोपितः। तेनोक्तं यत् पश्चिमबंगालस्य मुख्यमन्त्री ममता बनर्जी अवैध प्रवेशस्य समस्यायाः समाधाने विफला वर्तते। गृहमन्त्री अवोचत् यत् भारतीय जनता पार्टीति दलम् आगामि वर्षे सम्पत्स्यमाने पश्चिमबंगाल विधानसभा निर्वाचने बहुमतेन प्रशासनं रचयिष्यति। 19 के लोकसभा चुनाव में हमें 41% वोट मिले और 18 सीटें मिली और 21 के विधानसभा चुनाव में हमें 38% वोट मिले और 77 सीटें मिली। ये बहुत बड़ा अंतर है। जिस पार्टी को केवल 3 सीट मिले थे वो पार्टी 5 साल के ही अंतराल में 77 सीट प्राप्त करी। कृषि कृषक कल्याण मंत्री शिवराज सिंह चौहानः अवोचत् यत् संसदा वर्तमान आवश्यकताः निध्याय मनरेगा योजनायाः न्यूनताः अपाकर्तुं विकसित भारत जी रामजी विधेयकं पारितम्। श्री चौहानः अद्य मध्यप्रदेशस्य भोपालनगरे विकसित भारत रोजगार आजीविका गारंटी मिशन ग्रामीण इति योजनाम् आलक्ष्य वार्ताहर सम्मेलनं सम्बोधितवान्। विपक्षस्य योजनायाः नाम परिवर्तनारोपे तेनोक्तं यत् अमेरिका अतीतकाले यदा विपक्षिदलानि प्रशासने आसन् तदा आजीविका सम्बद्धानि योजनानां नामानि नैकधा परिवर्तितानि। श्री चौहानः अवदत् यत् विकसित भारत जी रामजी योजनायाम् इतोपि प्रभावपूर्णां विधातुं प्रधानमन्त्रिणः गतिशक्ति अभियानेन सह संयोजिता इति वार्ताः।